पुनातमा पुनन्तु मा देवजनाः पुनन्तु पुनबोधिया पुनन्तु विश्वाजवः जातवेदः पवित्रवतो पवित्रेण पुनाहिमा शुक्रेण देवदीद्यतो अग्ने कृत्वा क्रतुगुं ननो यते पवित्रमर्चसि अग्ने मृतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्याम् देवसविदः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनदे देव्यागारस्यै भक्वे स्तनवो वीरपृष्ठाः यामृन्दस्य धमाद्येषो वजग्गस्यामपदयोरयीनाम् वैश्वानरो रश्मिभिर्मा पुनातो वारः प्राणेने शरोमजो भोः द्यावा पृथिवी पयसापजोभिर्दावरी जज्ञे मा पुनीताम् बृहद्भिः सविदस्त्रुभिः वरशिष्टैर्देवमन्मभिः अग्ने रक्षै पुनाहिमा येन देवा पुनता येनापो दिव्यम् गजः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानेरध्येति ऋषभिः सम्भृतकं रतम् सपोतमश्नाति स्वतिरम् माधरिष्वना पावमानेर्योऽध्येति ऋषभिः सम्भृतकं रतम् तस्मै सरस्वती दुहे क्षैरकं सर्पिर्मधोदकम् पावमाने स्वस्तिगणेः चतुर्गाहि वयस्पतिः ऋषभिः सम्भृतो रसः ब्राह्मणे प्रभृतकं विदम् पावमानेर्तिशन्तुनः इमम् लोकमधो अमुङ्गामान् समर्थयन्तुनः देवैर्देवैः समावृताः पावमाने स्वस्त्यजनीः चतुर्गाहि कृतश्च्युतः ऋषभिः सम्भृतो रसः ब्राह्मणे प्रभृतकं विदम् येन देवाः पवित्रेण आत्मानं वरदे सदा तेन सहस्रधारेण पावमान्यपुनन्तमा प्राजापत्यं पवित्रं शतोज्जामगो हिरण्मयं तेन ब्रह्मविदो वयं बोधं ब्रह्म पुनीमहे इन्द्रस्वनेते दहमा पुनातो सोमस्वस्त्यावरुणः समीच्या यमो राजा प्रमणाभिः पुनातमा जातवेदा मोर्जयन्त्या पुनातो भूर्भुवस्सुवः तज्जन्यो रावणेमहे गातुं यज्ञाजा गातुं यज्ञपदये देवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगार भेषजं चतुष्पदे ॐ शान्तिः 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 वास्तोष्पदे प्रतिजाने कस्मान् सावेजो अनमेवो भवानः यत्वेमहे प्रदुर्नोधस्पजन्मये धृत्विपदे सञ्जरुष्पदे वास्तोष्पदे जग्मजा जगुंसदा देजक्षेमहिरन्वया गाढमत्या आवः क्षेमपदयोगे वर्णो जोऽयं भारतस्त्यभित्सदानः मीभावास्तोष्पदे विश्वारूपाण्या विषन् सखा सुदेवजेधिनः शिवागं शिवम्
रजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो मआवह मआवह जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनी श्रियम् देवीमुपह्वये श्रीर्मा देवीर्जुषताम् सोऽस्मिताम् हिरण्यप्राकारामार्द्राञ्ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवन्नाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तराजाच्च या अलक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह पातुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्ति
वृत्तिमृद्धिम् ददातु मे पिपासामलाञ्ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान् निर्नुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीगो सर्वभूतानाम् तामिहोपत्वये श्रियम् मनसः काममाकूतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य महिश्रीत्रजताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्रायः करिणीम् यष्टिम् पिङ्गळाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मी आवह आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् यातवेदो महावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतङ्गावोदात्योत्पान् विन्देयम् पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मम् मयि सन्निधत्स्व श्रिये जातः श्रिय आनिरीयाय श्रियम् वयोजनितृभ्यो दधाति श्रियम् वसाना अमृतत्वमायम् भवन्ति सत्यासामिथद्रौ श्रिय एवैनम् तच्छ्रियामा दधाति सन्ततमृचावषत्कृत्यम् सन्तत्यै सन्धीयते प्रजया पशुभिः य एवम् वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्ना जोर्वरिणान्तरिक्षम् महित्वा उपस्थेते देव्यदितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गो प्रश्निरक्रमीदसनन्मातरम् पुनः पितरम् च प्रयन्त्सुवः श्रद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचना व्यक्ष्यन्महिषः सुवः क्रुद्धः परोपमन्युना यदव
प्रवर्त्य सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीदा समुद्रवती सावित्री हनो देवी मह्यगे महोधरणी महो अध्यतिष्ठत् शृङ्गे शृङ्गे यज्ञे यज्ञे बिभीषणी इन्द्रपत्नी व्यापिनी सुरसरिधिः वायुमती जलशयनी श्रियं धाराजा सत्यन्धो परिमेदिनी परिधत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपान् पुण्यामस्य उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमजूर्या प्रतीचे मेनागौ हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे दिवं पृथिवीमन्तरिक्षम् तच्छ्रोणैति श्रव इच्छमानान्यग्रश्लोकं यजमानाय गृह्णवति गृणाहि प्रवचेदविधराधिपत्यै पयस्वतिरन्दिराशानो अस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषा नासहसो यामनोता बृहस्पतिर्मातरिष्ठोतवायुस्पन्धुवानावात अभिनागृणन्तु इष्टम्भो दिवो धरुणः पृथिव्या अस्येषा नाजगतो विष्णुपत्नी शन्नो मित्रश्चं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायु त्वमेव प्रत्यक्षं ब्रह्मादि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिश्शान्तिश्शान्तिः शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामा
आवीत् तद्वक्तारमावीत् आवीन्माम् आवीत् वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 नमो वाचे याचोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपतयः परा दुर्माहमृषीन् मन्त्रकृतो मन्त्रपतीम् परादाम् वैश्वदेवीम् वाचमुद्यासगुं शिवामदस्ताञ्जुष्टाम् देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहासिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासगो शुश्रूषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 शन्नो वातः भवताम् मातरिश्वासन्नस्तपतु सूर्यः अहानिशं भवन्तु नश्य गोरात्रिः प्रतिधीयताम् मुषनो व्युच्छतु समादित्य उदेतु नः शिवा नश्यन्तमा भवसु मृळीका सरस्वती माते व्योमसन्दृशे इदायैवास्त्वसि वास्तु मद्वास्तु मन्तो भूयास्मम वास्तोश्चित्स्मह्यवास्तु स भूयाद्योऽस्मान् द्वेष्टियम् च वयम् द्विष्मः प्रतिष्ठादि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठाया चित्मह्य प्रतिष्ठस्व भूयात् योऽस्मान् वेष्टियम् च वयम् विस्मः आवातवाहि भेषजम् विवातवाहि यद्रपः वयम् हि विश्वभेषजो देवानाम्
दूतयीयसे द्वाविमौ वातौ वात आसिन्धोरापरावतः रक्षम् मे अन्य आवादु परान्यावादु यद्रपः यददो वात ते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भोर्नयो भोर्न हृदे प्रणायोगं शिरारिषत् इन्द्रस्य गृहोऽसितं त्वा प्रपद्ये स गुस्साश्वः प्रहयन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्येनार्ताम् देवताम् प्रपद्ये श्मानमाखणम् प्रपद्ये प्रजापतेर्ब्रह्म कोशम् ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्दरम् बृहरग्नयः पर्वताश्च वादस्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमान प्राणापानौ मृत्योर्मापातम् प्राणापानौ मामाहासिष्टम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियम् दधातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो भ्राजो दधातु युभिरक्तुभिः परिपादमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः गजानश्चित्र आभुवदूते सदा वृधः सखा कयाशजिष्ठया वृता त्वा सत्यो मदानाम् मगौहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसु अभिजुणः सखीनामभिता चरित्रोणा शतं भवास्यूतिभिः सुपन्नावपदे दुरिन्द्रम् प्रियमेधा ऋषयो नाधमानाः अपध्वान्तमूर्णुहि पूर्धिचक्षुर्मुमुग्ध्यस्मान्निधयेव बद्धान् शन्नो देवीरभिष्टज आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याणाम् क्षयन्ते दर्शनीना अपोयाचामि भेषजम् सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूया सूर्योऽस्मान् वेष्टियम् च भजन् विस्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा जनः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगुं शमयतु अन्तरिक्षगं शान्तम् दत्वायुना शान्तम् तन्मे शान्तगं शुचगं शमयतु यो शान्ता सादित्येन शान्ता सा मे शान्ता
शान्ताशुचगुं शमयतु पृथिवी चान्तिरन्तरिक्षगुं शान्तिर्यो शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिर्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गो शान्तिरजा शान्तिरस्वः शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिर्देव शान्तिर्मे अस्तु शान्तिः याहगो शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये हस्ते च ह्रे च धृते च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमन तिष्ठन्तु मामागुश्रे च ह्रे च धृते च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामादिषु उदायुषा स्वायुषो दोषधीनागुं रसेनोत्पर्जन्यस्य शुष्मेणोदस्थाममृतागुम् अनु तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरते पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतको शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजीता स्याम शरदः शतं ज्योतिषसूर्यं दृशे यौदगान् महतोर्नवा विभ्राजमानश्चरिरस्य मध्यात् समावृषभो लोहिताक्षसूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आणीस्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा मही धारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवी गोंसदेवायदहं वेद तदहं धारयाणि मामद्वेदोऽधिविस्रसति मेधामनीषे मा विजतागुंसबीजे भूतस्य भव्यस्यावरुध्ये सर्वमायुरजानि सर्वमायुरजानि आभिर्गीर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजादिभो इष्टभाजो अधते स्यामा ब्रह्म प्रावादिष्म तन्नो माहासीत् ॐ शान्तिः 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 शीक्षां याख्यास्यामः वर्णस्वरः मात्राबलं समसन्तानः इत्युक्तः शीक्षाध्यायः नो यजा सहनौ ब्रह्मवर्चसम् अघातस्तगोहिताया उपनिषदं व्याख्यास्यावः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासगौहिता इत्याचक्षते आदिलोकम् पृथिवी पूर्वरूपम् योरुत्तररूपम् आकाशः सन्धिः आयुः सन्धानम् इत्यधिलोकम् अथादिज्योतिषम् अग्निः पूर्वरूपम्
पूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनकम् सन्धानम् इत्यधिविद्यम् अथाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननकम् सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अथराहनुः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति मामः सगुंहिताः य एवमेतामः सगुंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्छन्दसामृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव मेधया प्रणादे अमृतस्य देवधारणो भूयासम् शरीरं मे विदर्शनम् जिह्वा मे मधुमत्तमा नाभ्याम् भूरि विश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः कृतम् मे गोपाय आवहन्तीमि तन्वाना वाणाचिरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह सोमसाम् पशुभिः सह स्वा आमायन्तु ब्रह्मचारिणः स्वाहा यशो जने सा निस्वाहा श्रेयान्वस्य सोऽसा निस्वाहा भगप्रविशा निस्वाहा समाभग प्रविश स्वाहा अस्मिन् सहस्रशाखे विभगाहं त्वयि मृजे स्वाहा यदा प्रवतायन्ति यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमावत्यस्व भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृतयः आसामोहस्मैताम् चतुर्थे माहाचमस्यः प्रवेदयते महा इति तद्ब्रह्मा आत्मा अङ्गान्यन्या देवताः भूरिति वा अयम् लोकः भुव इत्यन्तरिक्षम् सुवरित्यसो लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुवजिति वायुः सुवरित्यादित्यः मा इति चन्द्रमा चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वारुचः भुव इति सामानि सुवरिति यजोगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुवजित्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते ताव एताश्चरस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः आयो वेद वेद ब्रह्मा सर्वेऽस्मै देवा बलिमावहन्ति स य एषोऽन्तरिक्षम्
अन्तर्हृदय आकाशः तस्मिन्नयम् पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्बते इन्द्रयोनिः यत्रासौ केशान्तो विवर्तते यमो यजीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुवजिति वायौ सुवरित्यादित्ये मायिति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्परिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरम् ब्रह्म सत्यात्मप्राणारामम् मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्वा दिव्यन्तरिक्षम् ज्योतिषो वान्दरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रम् मनोवाक् चर्ममागो सर्गस्नावास्थिमज्जा एतदधिविधाय रुचिरवोचत् पाङ्क्तम् वा इदगुम् सर्वम् पाङ्क्तेनैव पाङ्क्यस्पृणोतीति ओमिति ब्रह्मा ओमितीरगुं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं शोमिति शस्त्राणि शगुंसन्ति ओमित्यर्थर्यौ प्रतिकरम् प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यम् च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजारिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तपयिरिडपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने वेदि नाको मौद्गल्यः तद्धिदपस्तद्धिदपः अहं वृक्षस्य रेरिवा कीर्तिपृष्ठम् गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुंसवर्चसम् सुमेधा अमृतोक्षितः गिरित्रिजङ्गोर्वेदानुवचनम् वेदमनूच्याचार्योऽन्तेवासिनमनुषास्ति सत्यम् वद धर्मम् चरा अध्यायान्मा प्रमद आचार्याय प्रियम् धनमाहृत्य
अस्य प्रजातन्तुं मा व्यवच्छेत्सि सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यै न प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् धिया देयम् संविदा देयम् अथ यदि ते कर्म विजिगित्सा वा वृत्तविजिगित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ता अलूक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ता अलूक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एषा देशा एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रश्चं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मादि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् प्रथमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीद्वक्तारम् ॐ शान्तिः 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 ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यम् ज्ञानमनन्तम् ब्रह्म यो वेद निहितं गुहायाम् परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चिदेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायो वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः तद्येदमेव शिरः अयम् दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं बुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नात् वै प्रजाः प्रजायन्ते याः काश्च पृथिवीश्रिताः अधो अन्नेनैव
इव जीवन्ति अथैनदपि यन्त्यन्ततः न गुहि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वैतेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते न गुहि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते आद्यतेऽत्ति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वायेरस्मारन्नरसमजात् अन्योऽन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य प्राण एव शिरः ज्ञानो दक्षिणः पक्षः अपानवुत्तरः पक्षः आकाश आत्मा पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देव अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वायेरस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य यजुरेव शिरः दक्षिणः पक्षः वामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वायेरस्मान् मनोमयात् अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वायेरस्मात् विज्ञानमयात् अन्योन्तर आत्मानन्दमयः
कामयः येनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छम् प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्ततोति दुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अधातो न प्रश्नाः उत विद्वानमुल्लोकम् प्रेत्य कश्चन गच्छति आहो विद्वानमुल्लोकम् प्रेत्य कश्चित् समश्नुत सो कामयत बहुस्याम् प्रजायेति सतपोतप्यत तपस्तप्त्वा इदगुम् सर्वमसृजत यदिदम् किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनु प्रविश्य सच्चत्यच्च भवत् निरुक्तम् च निरुक्तम् च निलयनम् च निलयनम् च विज्ञानम् च विज्ञानम् च सत्यम् च ऋतम् च सत्यमभवत् यदिदम् किञ्च सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्रासीत् ततो वै सदजायत तदात्मानग्रस्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वैदत्सुकृतम् रसो वै सः लब्ध्वानन्दे भवति ओह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति यदा एवैष एतस्मिन्न दृश्येनात्मे निरुक्ते निलयने भयम् प्रतिष्ठाम् विन्दते अथ सो भयम् गतो भवति यदा एवैष एतस्मिन्नुदरमन्तरम् कुरुते अथ तस्य भयम् भवति तत्त्वेव भयम् विदुषो मन्वानस्य तदप्येष श्लोको भवति देशास्मात् वादः भवते भीषोदेति सूर्यः देशास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति देशानन्दस्य मे मागुंसा भवति युवा स्यात् साधु युवाध्यायकः आदिष्ठो दृढिष्ठो बलिष्ठः तस्येयम् पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतम् मानुषा आनन्दाः स एको मनुष्य गन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ये शतम् मनुष्य गन्धर्वाणामानन्दः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतम् देवगन्धर्वाणामानन्दाः स एकपितॄणाञ्चिरलोकलोकानामानन्दः श्रोत्रियस्य
श्रोत्रियस्य च कामः तस्य तेजेशदम् पितॄणाञ्चिरलोकलोकानामानन्दाः स एक आजानजानान् देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमाजानजानान् देवानामानन्दाः एकः कर्म देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य च कामः तस्य ते ये शतं कर्म देवानां देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य च कामः तस्य तेजेशदम् देवानामानन्दः स एक इन्द्रस्यानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतिरानन्दः श्रोत्रियस्य च कामः तस्य तेजेशदम् बृहस्पतिरानन्दः स एकः प्रजापतेरानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतं प्रजापतेरानन्दाः स एको ब्रह्मण आनन्दः श्रोत्रियस्य च कामः तस्य यश्चायम् पुरुषे यश्चासावादित्ये स एकः स य एवं वित् अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामति वेदम् प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति वेदम् विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति करप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेदे कुतश्च नीति एतगुंहवावन तपति महगुं साधुना करवम् किमहं पापमकरवमिति य एवं विद्वानेते आत्मानः स्पृणुते उभे ह्येवैष एते आत्मानः स्पृणुते एवं वेद इत्युपनिषत् भृगुर्वै वारुणिः वरुणं पितरमुपससार हे भगवो ब्रह्मेति तस्मा एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगुंहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयञ्चभिसंविशन्ति तद्विजिज्ञासस्व ब्रह्मेति सतपोतप्यता परपस्तत्त्वा अन्नं ब्रह्मे दिव्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयञ्चभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तनोहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति तपोत
तप्यता सुरवस्तप्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयञ्चभिसंविशन्ति तद्विज्ञाय देव वरुणं पितरमुपददार अधीहि भगवो ब्रह्मेति भगवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति तपो तप्यता तपस्तप्त्वा मनो ब्रह्मेति व्यजानात् मनसो एव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयञ्चभिसंविशन्ति तद्विज्ञाय पुनरेव वरुणं पितरमुपददार अधीहि भगवो ब्रह्मेति भगवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति स तपो तप्यता सर्वस्तप्त्वा वन्देवेभ्यो अमृतस्य न यो मा ददाति स इदेव मा नमन्नमदन्तमात्मे अहं विश्वं भुवनमभ्यभवान् ज्योतिः य एवं वेद इत्युपनिषत्
బావి కంటే నిక్కుడా